ओंकारो बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तुभ्यम् ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंधारु ब्रह्ममूर्ति प्रणवतनुदरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणि सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् वृषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणम् अष्टमस्कंध द्वादश अध्याय। मोहिनी रूप देखि शिवंकर मोह। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरुर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। श्रीबादरायणेरुवाच वृषध्वजो निसमेध्यं जोषितरूपेण दानवान् मोहयित्वा सुरगणान् हरिः सोममपाययत्। वृषम् आरुह्य गिरिशः सर्वभूतगणैर्वृतः सह देव्या जजौ द्रष्टुं जत्रास्ते मधुसूदनः। स्वभाजितो भगवता सादरं सोमया भव सुपविष्ट उवाचेदं प्रतिपूज्य स्मयन् हरिम्। श्रीमहादेव उवाच देवदेव जगद्व्यापी जगदीश जगन्मय सर्वेषामपि भावानां त्वमात्मा हेतुरीश्वर। आद्यन्तवस्य जन्मध्यम् इदम् अन्यदहं वै यतो अव्ययस्य नैतानि तत्सत्यं ब्रह्मचित् भवान्। तवैव चरणाम्भोजं श्रेयस्कामानिराशिष विसृज्य अभयतः संगं मुनयः समुपासते। त्वं ब्रह्म पूर्णममृतं विगुणं विशोकम् आनन्दमात्रम् अविकारम् अनन्यधन्यम्। विश्वस्य हेतुरुदयस्थितिसंयमानम् आत्मेश्वरश्च तदपेक्ष्य तदानपेक्ष्य एकस्त्वमेव सदसत् द्वयम् अद्वयम् च
स्वर्णं कृताकृतमिव विवेह वस्तु वेद अज्ञानतस्त्वयि जनैर्विहितो विकल्पो यस्मात् गुणैर्व्यतिकरो निरुपाधिकस्य एकस्त्वमेव सदसत् द्वयम् अद्वयं च स्वर्णं कृताकृतमिवेह न वस्तु भेद अज्ञानतस्त्वयि जनैर्विहितो विकल्पो यस्मात् गुणैर्व्यतिकरो निरुपाधिकस्य त्वां ब्रह्म केचिदवयन्तु धर्ममेके एके परं सदसतः पुरुषं परेशम् अन्ये वयन्ति नवशक्तियुतं परं त्वां केचिन्महापुरुषम् अव्ययमात्मतन्त्रम् नाहं परायुर्षयो न मरीचिमुख्या जानन्ति यद्विरचितं खलु सत्त्वसर्गः जन्मायया मुषितचेतसै सदज्जै मर्त्यादय किमुदसस्त्वत् अभद्रवृत्तः सत्त्वं समाहिति मदः स्थितिजन्मनाशं भूते हितं तजगतो भवबन्धमोक्षौ वायुरितथा विशतीखं च चराचराख्यं सर्वं तत्त्वं तत्त्वात्मकं त्वया अवगोमवरुणस्वे अवतार मया दृष्टा रममाणस्य ते गुणैः सोऽहं तत् द्रष्टुमिच्छामि यत्तेजोषु वपुर्धृतं येन सम्मोहिता दैत्याः पायिताश्चामृतं सुराः तद्विदृक्य वो आयाता परं कौतूहलं विनः श्रीशुक उवाच एवम् अभ्यर्थितो विष्णुर्भगवान् शूलपाणिना रहस्य भावगम्भीरं गिरिशं प्रत्यभाषत श्रीभगवानुवाच कौतूहलाय दैत्यानां जोषिद्वेषो मया कृतः पश्यता सुरकार्याणि गते पीयूषभाजने तत्तेऽहं दर्शयिष्यामि दिदृक्षो सुरसत्तमं कामिनां बहुमन्तव्यं सङ्कल्पप्रभवोदयम् श्रीशुक उवाच इति ब्रुवाण भगवान् तत्रैवान्तरधीयत सर्वतश्चारयं चक्षुर्भवास्ते मया ततो ददर्श पवने वरस्त्रियं विचित्रपुष्पारुणपल्लवद्रुमे विक्रीडतिं कन्दुकलीलयालसत् दुकुलपर्यस्तनितम्बमेखलाम् आवर्तनोद्वर्तनकम्पितस्तन प्रकृष्टहारोर्वरैः पदे पदे प्रभज्यमानामिव मध्यतस्थल पदप्रवालं नयतिं ततस्ततः दिक्षुभ्रमत्कन्दुकचापलैर्भृशं प्रद्विग्नतारायतलोललोचनां स्वक्वर्णविभ्राजितकुण्डलोल्लस कपोलनीलालकमण्डितानां स्वथद्दुकुलं कवरीं च विच्युतां सन्नह्यतिं वामकरेण वल्गुना विनिघ्नतिमन्यकरेण कन्दुकं विमोहयन्ति जगदात्ममायया तां वीक्ष्य देवो इति कन्दुकलीलये सत् मृडास्फुटस्मितविसृष्टकटाक्षमुष्टः स्त्रीपेक्षण प्रतिसमेक्षण विह्वलात्मा नात्मानमन्तिकवां सगुणांस्तदेव तस्याः पराग्रासतु जदा गतो विदूरं तमनुव्रतश्रिया वासः ससूत्रं लघुमारुतो हरत् भवस्य देवस्य क्रीडानुपश्यतः एवं तां रुचिरापाङ्गीं दर्शनीयां मनोरमां दृष्ट्वा तस्यां मनश्चक्रे विसर्जन्त्यां भवक्रीडा तयापहृतविज्ञान तत्कृतस्मरविह्वल भवान्या अपि अपश्यन्त्या गतहि स्त्रीपदं जजो सा तमायान्तमालोक्य विवस्त्रा व्रीडिता भृशं
निलीयमाना वृक्षेषु हसन्ति नन्नुतिष्ठत तामन्नो गच्छत् भगवान् भवः प्रमुसितेन्द्रियः कामस्य च वसन्नीत करेणुमिव दूतपः सोऽनुव्रजाति वेगेन गृहीत्वान् इच्छितं स्त्रियं केशबन्ध उपानीय बाहुभ्यां परिसस्वदे सोपगूढा भगवता करिणा करिणी तथा इतस्ततः प्रसर्पन्ति विप्रकीर्ण शिरोरुहा आत्मानं मोचयित्वङ्गसुरसर्वभुजान्तरात् प्राद्रवत्सा पृथुश्रोणी मायादेव विनिर्मिता तस्यासौ पदवीं रुद्रौ विष्णोरद्भुतकर्मणः प्रत्यपद्यत कामेन वैरिणेव विनिर्जितः तस्यासौ पदवीं रुद्रौ विष्णोरद्भुतकर्मणः प्रत्यपद्यत कामेन वैरिणेव विनिर्जितः तस्यानुधावतो रेत स्कन्धामोघरेतस सुष्मिणो जूतपस्येव वासितामनुधावतः यत्र यत्र पतन्मह्यां रेतस्तस्य महात्मनः तानि रूप्यश्च हिम्नश्च क्षेत्राण्यासन्महीपते सरित्सरस्सु शैलेषु वनेषु उपवनेषु च यत्र क्व चासन्नशय तत्र सन्निहितो हरः स्कन्ने रेतशिशो पश्चात् आत्मानं देवमायया जडीकृतं नृपश्रेष्ठ सन्न्यवर्त्यत कस्मलात् अथावगतमहात्म्यो आत्मनो जगदात्मनः अपरिज्ञवीर्यस्य न मेने तदुहाद्भुतम् तमविक्लवं मृडमालक्ष्य मधुसूदनः उवाच परमः प्रीतो बिभ्रत्सां पौरुषीं तनुं श्रीभगवानुवाच दृष्ट्वा त्वं विबुधश्रेष्ठ स्वां निष्ठामात्मना स्थितो जन्मे स्त्रीरूपया स्वैरं मोहितव्यं वयमायया को नो मेति तरेन्मायां विषक्तस्तद्रुते पुमान् तां विसृजतिं भावान् दुस्तराम् अकृतात्मभिः से अयं गुणमयी माया न त्वामभिभविष्यति मया समेता कालेन कालरूपेण भागसः श्रीशुक उवाच एवं भगवता राजन् श्रीवत्साङ्केन सत्कृतः आमन्त्र्य तं परिक्रम्य सगणः शालयं जजोः आत्मा सभूतां तां मायां भवानीं भगवान् भव संसतां ऋषिमुख्यानां प्रीत्या चष्टात् भारत अपि व्यपश्य समजस्य मायां परस्य पुंसः परदेवताया अहं फलानां ऋषभो विमुह्ये दयावसन्ने इमुतः स्वतन्त्रा जं मायापृच्छस्तोपेत्योगात् समासहस्रान्तम् उपरतं वै स एष साक्षात् पुरुषः पुराणो न यत्र कालो विशते न वेद श्रीशुक उवाच इति तेभिहितस्तात विक्रम सार्वधन्वन सिन्धोर्निर्मथने येन धृतः पृष्ठे महाचलः एतन्मुहुः कीर्तयतो नृशृण्वतो न रिष्यते जातु समुद्यमः क्वचित् यत्पुत्तमश्लोकगुणानुवर्णनं समस्तसंसार परिश्रमापहम् असद्विषयम् अङ्घ्रिं भागगम्यं प्रपन्नान् अमृतम् अमरवर्जान् नाशयसिन्धुमध्यं कपटयुवतिवेशो मोहयञ्जः सुरारिं स्तमः उपश्रुतानां कामपुरं नतोऽस्मि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां
अष्टमस्कन्धे शङ्करमोहनं नाम द्वादशोऽध्यायः। भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषः न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।